देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते सुराभङ्गातमालादि यद्यद्भवेद्धिमादकम् तद्भक्षयेत्पिबेन्नैव धूम्रपानमपि त्यजेत् मनुष्याणां पशूनां वा मत्पुणादेश्च पक्षिणां केषाञ्चिज्जीवजन्तूनां हिंसाकार्या न कर्हिचित् कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते सुराभङ्गातमालादि यद्यद्भवेद्धिमादकम् तद्भक्षयेत्पिबेन्नैव धूम्रपानमपि त्यजेत् मनुष्याणां पशूनां वा मत्पुणादेश्च पक्षिणां केषाञ्चिज्जीवजन्तूनां हिंसाकार्या न कर्हिचित् कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च